हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न सुतार्थ्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः श्रेणोयाम देव वज्रं पश्वेमा च विर्जजतराः स्थिरैरङ्गै सुष्ठु वागुंसस्तनो दिव्यासेमाहि देवाहितं जलायुः द्योः शान्तिरन्तरिक्षागुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्तिः शान्तिः शान्तिः